अग्रिमः श्लोकः तर्हि आयुर्वर्षशतं नृणां परिमितम् आयुर्वर्षशतं नृणां परिमितं रात्रौ तदर्धं गतम् रात्रौ तदर्धं गतम् तस्यार्धस्य परस्य चार्धमपरम् तस्यार्धस्य परस्य चार्धमपरम् बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितम् सेवादिभिर्नीयते जीवे वारितरङ्गचञ्चलतरे सौख्यं कुतः प्राणिनाम् आयुः वर्षशतं नृणां परिमितं रात्रौ तदर्धं गतं तस्य अर्धस्य परस्य च अर्धम् अपरं बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितं सेवादिभिः नीयते जीवे वारितरङ्गचञ्चलतरे सौख्यं कुतः प्राणिनाम् अस्मिन् श्लोके भर्तृहरिः एकां गणनां ददाति सम्यक् मनुष्यस्य सुखेन जीवनं कर्तुं कति दिनानि लभ्यन्ते गणनां करोति सः वस्तुतः अन्ये सर्वे श्लोकाः नीतिशतकस्थाः श्लोकाः एषः श्लोकः वैराग्यशतके अस्ति भर्तृहरिणा 3 शतकानि लिखितानि एषः श्लोकः वैराग्यशतके अस्ति सः वदन्नस्ति मनुष्यस्य आयुः कियत् इति चेत् पूर्णम् आयुष्यम् इत्युक्ते 100 वर्षाणि सामान्यतः केचन अपवादरूपेण 5,100 वर्षाणि जीवन्ति सामान्यतः 100 वर्षाणि अपि बहवः न जीवन्ति न वा सम्यक् जीवति चेत् 100 वर्षाणि मनुष्यः जीवति अतः आयुः वर्षशतम् आयुः नृणां परिमितं नृणां मनुष्याणां नृ इति एकः शब्दः अस्ति नरौ नरः इति रूपाणि भवन्ति मनुष्याणाम् इत्यर्थे नृणाम् आयुः 100 वर्षाणि अतः नृणाम् आयुः वर्षशतम् इति परिमितम् अस्ति 100 वर्षाणि सन्ति किन्तु तत्र रात्रौ तदर्धं गतम् एतद् यदा लिखितं भर्तृहरेः काले तस्मिन् काले तु एतादृश एलेक्ट्रिसिटी नासीत् रात्रिः आगता इति चेत् अनन्तरं दिनं समाप्तम् इत्येव अर्थः वयमपि बाल्ये दृष्टवन्तः अस्माकं ग्रामे सर्वत्र रात्रौ 7:15 7:30 भोजनं 7:30 निद्रा एव तथा इत्युक्ते रात्रिः इत्युक्ते दिनं तत्र समाप्तमेव इत्यर्थः अतः आयुष्यस्य अर्धभागः रात्रौ गतं तदा किमपि कर्तुं न शक्यते इत्यर्थः अतः आयुः वर्षशतं नृणां परिमितम् अस्ति तदर्धं तत्र अर्धं रात्रौ गतं नाम 50 वर्षाणि तत्र गतानि सन्ति पुनः कति सन्ति 50 वर्षाणि सन्ति तस्य अर्धस्य परस्य नाम परस्य तस्य अर्धस्य अनन्तरं शिष्टस्य अर्धस्य अपरम् अर्धम् इत्युक्ते पुनः कति वर्षाणि तस्य अर्धम् इत्युक्ते 25 वर्षाणि बालत्ववृद्धत्वयोः इत्युक्ते 12.5 वर्षाणि बालत्वम् इत्युक्ते बाल्ये उत्तमं कार्यं किम् अनुत्तमं किमपि न जानाति बालः बाले तदायुष्यं गतं पुनः अन्ते 12.5 वर्षाणि अतीव वार्धकं किं करणीयं न करणीयं न ज्ञायते अतः बालत्ववृद्धत्वयोः पुनः कानिचित् वर्षाणि गतानि अतः शिष्टं कति इदानीं 25 वर्षाणि शिष्टानि
तत्पुनः शेषं व्याधि वियोग दुःखसहितं सेवादिभिः नीयते। तत्रापि पुनः अनेकवारं व्याधिः भवति, रोगः भवति, पुनः कदाचित् वियोगः भवति, बन्धुजनानां वियोगः इत्यादिकं भवति, व्याधि वियोग, तस्मात् कारणात् दुःखं भवति। तद्दुःखादिभिः पुनः कदाचित् अन्यस्य सेवा करणीया भवति, सेवादिभिः नीयते। सः कालः शेषं व्याधि वियोग दुःखसहितं सेवादिभिः नीयते, सः कालः। तस्मात् कारणात् अन्ते वदति जीवे वारि तरंग चञ्चलतरे। अस्माकं जीवः नाम जीवनं यदस्ति एतद् वारि तरङ्गवत् चञ्चलतरं। वारि नाम जलं, जलस्य तरङ्गः एकत्र तिष्ठति वा? न खलु। अतः वारि तरङ्गवत् चञ्चलतरम्, अत्यन्तं चञ्चलं भवति अस्माकं जीवः। वारि तरङ्ग चञ्चलतरे जीवे प्राणिनां सौख्यं कुतः? कुत्र अस्ति सौख्यं? सौख्यमेव नास्ति इत्यर्थः। अतः लब्धे समये एव यथा कथमपि अस्माभिः सौख्यं प्राप्तव्यम्। पुनः एकवारं वदामि, पश्यन्तु। नृणाम् आयुः वर्षशतं परिमितं। वर्षशतम् इति लिमिटेड् अस्ति, परिमितम् अस्ति। तदर्थं रात्रौ गतं, तस्य अर्थं रात्रौ गतं भवति इति अध्ययनं कुर्वन्तु आवश्यकं चेत्। परस्य तस्य अर्धस्य, तत्र विद्यमानस्य अर्धस्य अपरम् अर्धं बालत्व वृद्धत्वयोः गच्छति। सो बालत्वस्य निमित्तं वृद्धत्वस्य निमित्तं बालत्व वृद्धत्वयोः गतं भवति। शेषं यदस्ति तद् शेषं कीदृशं? व्याधि वियोग दुःखसहितं शेषं। व्याधि वियोग दुःखम् इत्यादिभिः सहितमस्ति। शिष्टम् आयुः यदस्ति तद् पुनः सेवादिभिः नीयते। सेवा इत्यादि कार्यैः नीयते, याप्यते, सः कालः एवं गच्छति। एतस्मात् कारणात् अन्ते वारितरङ्गचञ्चलतरे जीवे प्राणिना कुतः सौख्यम् अस्ति? अतः सौख्यं नास्ति इति धर्मः। स्वल्पे काले एव सौख्यम् अस्ति, अस्माभिः उत्तमानि कार्याणि करणीयानि इति समीचीनं वदामि। शब्दद्वयमस्ति। अकारान्तपुल्लिङ्गः नरशब्दोऽपि अस्ति। नरः, नरौ, नराः इति रूपाणि भवन्ति। अकारान्तपुल्लिङ्गः नरशब्दः। अन्यः शब्दः अस्ति नृशब्दः। ऋकारान्तः नृशब्दः। तस्य रूपाणि भवन्ति ना, नरौ, नरः। ना, नरौ, नरः इति रूपाणि भवन्ति। रूपद्वयम् इत्युक्ते शब्दद्वयमस्ति। अस्माकं देवः अस्ति किल, हिरण्यकशिपोः मारणं कृतवान्, सः नरसिंहः अपि नृसिंहः द्वयमपि वक्तुं शक्यते। नरसिंहः नृसिंहः अपि स एव पर्यायरूपेण। नरः इस् इक्वल् टु नृ न इति लेखनं। प्रथमाविभक्तिं लिखति चेत् नरः इस् इक्वल् टु न इति लेखितं। नरपः भवितुमर्हति निश्चयेन। राजा यः अस्ति नृन् पाति इति नृपः, नरान् पाति इति नरपः। किन्तु नरपः इति प्रसिद्धिः नास्ति, नृपः इति प्रसिद्धिः अस्ति। बहु समीचीनम्, उत्तमं, सम्यक् उक्तं। नृपः अपि भवितुमर्हति, नरपः अपि भवितुमर्हति। तर्हि नृ इति ऋकारान्तशब्दोऽपि अस्ति इति वयं ज्ञातवन्तः। समीचीनं। पाति नाम रक्षति, पारक्षणे इति धातुः। नृन् पाति, मनुष्यान् रक्षति इति नृपः राजा। तर्हि तात्पर्यं ज्ञातमभवत्। अग्रे गच्छामः। अद्य समाप्य प्रश्नोत्तरमपि समापनीयमस्ति। प्रश्नोत्तरं सर्वं न वदामि,
केवलं सूचयामि तत्र अत्र इति तावत्। अग्रिमः श्लोकः अस्ति, अतीव सरलः श्लोकः। दानं भोगो नाशः तिस्रः गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। पदविभागः। दानं भोगः नाशः तिस्रः गतयः भवन्ति वित्तस्य यः न ददाति न भुङ्क्ते तस्य तृतीया गतिः भवति। सन्धीन् न उक्तवान्। पूर्वतनश्लोके वक्तव्यं चेत् आयुः वर्षशतम् आयुर्वर्षशतं विसर्गसन्धिः रेपः आगतः अस्ति। तस्यार्धस्य सवर्णदीर्घसन्धिः अस्ति। अनन्तरं सेवादिभिः नीयते सेवादिभिर्नीयते विसर्गसन्धिः अस्ति, रेपः आगतः अस्ति। तावदेव न वा? अस्मिन् श्लोके पदविभागं कृतवान् वा अहं? दानं भोगः नाशः तिस्रः गतयः भवन्ति वित्तस्य यः न ददाति न भुङ्क्ते तस्य तृतीया गतिः भवति। वित्तस्य तिस्रः गतयः भवन्ति। भर्तृहरिः वदति वित्तस्य, वित्तं नाम धनं सम्पत्तिः, तस्य वित्तस्य तिस्रः गतयः भवन्ति। गतिशब्दः स्त्रीलिङ्गे अस्ति, अतः तिस्रः गतयः भवन्ति। काः काः इति चेत् दानं, धनम् अस्ति चेत् किं कर्तुं शक्यते? दानं करणीयं। दानम् इति एका गतिः। द्वितीया गतिः अस्ति भोगः। दानं न करोति, स्वयं सम्यक् उपभोगं करोति कश्चन जनः, अतः वित्तस्य द्वितीया गतिः नाम भोगः। तृतीया गतिः अस्ति नाशः। नाशः भवितुमर्हति। एवं दानं भोगः नाशः इति वित्तस्य तिस्रः गतयः भवन्ति। धनस्य तिस्रः गतयः भवन्ति। काः काः? दानं भोगः नाशः। कस्यचित् समीपे धनम् अस्ति किन्तु सः न ददाति। यः न ददाति, यः मनुष्यः अस्ति सः किं करोति? धनमस्ति चेत् अपि न ददाति, दानं न करोति, स्वयमपि न भुङ्क्ते, स्वयमपि न खादति, धनं खादति इति न, धनस्य व्ययं कृत्वा सुखोपभोगमपि न करोति, स्वयम् उपभोगमपि न करोति। तस्य धनस्य तादृशं यद्धनमस्ति स्वयमपि न उपयुङ्क्ते, अन्येभ्यः अपि न ददाति, केवलं धनं ब्याङ्क् मध्ये अस्ति, तस्य किं भवति इति चेत् तस्य तृतीया गतिः भवति। तृतीया गतिः नाम का गतिः? नाशः। सः यदा मृतः भवति अनन्तरं तद्धनं व्यर्थं भवति। अतः दानं भोगः नाशः इति वित्तस्य तिस्रः गतयः भवन्ति। अत्र तस्य इति पदं तस्य नाम वित्तस्य, तस्य वित्तस्य इत्येव। यः न ददाति स्वयं च न भुङ्क्ते तस्य नाम तस्य धनस्य, तस्य समीपे विद्यमानस्य धनस्य धनाय एव प्रयुक्तः। यः न ददाति नाम एकः मनुष्यः, यः मनुष्यः न ददाति, यः स्वयमपि न भुङ्क्ते तस्य समीपे स्थितस्य धनस्य, अतः तस्य नाम तस्य धनस्य इत्यर्थः। तस्य समीपे विद्यमानस्य धनस्य तृतीया गतिः नाम नाशः एव भविष्यति। अतः धनमस्ति चेत् किं करणीयम्? एकं तु दानरूपेण दातव्यं, नो चेत् किं करणीयं? स्वयम् उपभोगः करणीयः, नो चेत् किं भवति? अन्ते नाशः। अन्वयं वदामि पुनः। दानं भोगः नाशः इति
इति पार्श्वे स्थापयन्तु। वित्तस्य तिस्रः गतयः भवन्ति, धनस्य तिस्रः गतयः भवन्ति। यः न ददाति नाम यः धनी अथवा धनिकः न ददाति, न भुङ्क्ते स्वयमपि भोगं न करोति, तस्य नाम तस्य समीपे विद्यमानस्य धनस्य इति अर्थः स्वीकर्यते। तस्य धनस्य तृतीया गतिः भवति, नाम नाशः भवति। सर्वे शब्दाः ज्ञाताः वा? संशयः नास्ति? पुनः तात्पर्यं वक्तव्यं वा? अन्वयः। वित्तस्य दानं भोगः नाशः इति तिस्रः गतयः भवन्ति। यः न ददाति न भुङ्क्ते, तस्य नाम तस्य समीपे स्थितस्य धनस्य तृतीया गतिः आवरणे नाशः इति लिखति, नाशः भवति। प्रश्नः भवति वा? भोगो नाशः इत्यत्र विसर्गसन्धिः उकारः आगतः अस्ति, अनन्तरं गुणः भोगो नाशः। नाशस्तिस्रः, तत्र नाशः तिस्रः, नाशस्तिस्रः विसर्गस्य सकारः आगतः अस्ति। तिस्रः गतयः, तिस्रो गतयः विसर्गस्य उकारः आगतः अस्ति, गुणः आगतः अस्ति। गतयः भवन्ति, गतयो भवन्ति, अत्रापि विसर्गस्य उकारः अस्ति, गुणः आगतः अस्ति। यो न ददाति, यो न, तत्रापि यः न विसर्गस्य उकारः आगतः अस्ति, अनन्तरं यो इति भवति, यो न ददाति न भुङ्क्ते, तस्य तृतीया गतिर्भवति, गतिः भवति, गतिर्भवति, विसर्गस्य रेफः